चिप्लुण्कर् महानसे हार्दं स्वागतम्। अद्य वयं केमुकपत्रम् उपयुज्य तेट्लानामकं क्वथितं निर्मामः। अधिकतया क्वथितमिदं आषाढमासे निर्मीयते। अयं वर्षर्तुः इति कारणेन उष्णप्रकृतिवतां पदार्थानां निर्माणं प्रायः अस्मिन् समये क्रियते। केमुकसस्यमपि उष्णप्रकृतियुक्तम्। इदानीं केमुकस्य गुणान् आयुर्वेदशास्त्रानुसारं जानीमः। केमुकं कटुकं पाके तिक्तं ग्राहिहिमं लघु दीपनं पाचनं हृद्यं कफपित्तज्वरापहम् कुष्ठकासप्रमेहास्त्रनाशनं वातलं कटु। एवं केमुके कटुत्वं, पाके तिक्तत्वं, ग्राहित्वं, शीतलत्वं, लघुत्वं, अग्निदीपनत्वं, पाचनत्वं, हृद्यत्वं, कफपित्तज्वरकुष्ठकासप्रमेहास्त्रनाशित्वं, वातलत्वं, पटुत्वं च भवतीति आयुर्वेदे प्रोक्तम्। इदानीं वयं केमुकपत्राणि आहरामः। क्वथितस्य निर्माणार्थं पत्राणाम् आहरणसमये लघूनि कोमलानि च पत्राणि आहर्तव्यानि। इदानीं पत्राणि समीचीनतया प्रक्षाल्य एवं प्रकारेण प्रसार्य एकं दिनं यावत् एवमेव स्थापयामः। तावत् पत्राणि किञ्चित् म्लानानि भवन्ति। एवं करणेन पत्राणां पुटीकरणसमये सौकर्यं भवति। अधुना द्वितीयं दिनं, पत्राणि समीचीनतया म्लानानि। इदानीं एकैकं पत्रं स्वीकृत्य एवं प्रकारेण हस्तेन पुटीकृत्य ग्रन्थिम् आरचयामः। पत्राणि म्लानानि न भवन्ति चेत् ग्रथनसमये छिन्नानि भवेयुः। अधुना मया एकस्मिन् पत्रे ग्रन्थिः आरचिता। प्रादेशिकभाषायाम् एतत् तेट्ला इति नाम्ना कथ्यते। अवशिष्टानां पत्राणाम् अपि एवमेव ग्रथनं कृत्वा सज्जीकुर्मः। अधुना सर्वाणि पत्राणि पुटीकृत्य ग्रथितानि। इदानीं क्वथितं निर्मामः। आदौ एकस्मिन् पात्रे जलं संस्थाप्य अत्र तेट्ला ग्रन्थिं स्थापयामः। इदानीमत्र त्वचं निष्कास्य पनसबीजानि स्थापयामः। एवमेव मङ्गलूरु उर्वारुकम् अपि खण्डशः कर्तयित्वा अत्र योजयामः। मङ्गलूरु उर्वारुकं, पनसबीजानि च अत्र ऐच्छिकानि। योजयामश्चेत् रुचिः सम्यक् भवति। पुनः अत्र कृष्णनिम्बपर्णानि, तिन्त्रिण्याः रसं, हरिद्राचूर्णं, किञ्चित् तैलं च योजयित्वा मिश्रणं कृत्वा शरावं पिधाय पञ्चदशनिमेषान् यावत् पचामः। तावता क्वथिते योजयितुम् उपस्करं सज्जीकुर्मः। एतन्निमित्तम् एकस्मिन् पात्रे तैलं, मेथिकां, माषदलानि, धान्यकबीजानि, रक्तमरीचिकाः,
हिंगु च योजयित्वा किञ्चित् भर्जयामः। अधुना अत्र जीरकं कृष्णनिम्बपर्णानि च योजयित्वा समीचीनतया भर्जयामः। माषदलानां रक्तमरीचिकायाश्च वर्णे परिवर्तनं जातम्। भर्जनं पर्याप्तम्। अग्निं निर्वापयामः। उपस्करोयम् अनुष्णः भवतु। अनन्तरं पेषणं कुर्मः। इदानीं उपस्करः अनुष्णः जातः। मिश्रकपात्रे आघर्षितं नारिकेलं भर्जितं उपस्करं जलं च संयोज्य मसृणतया पेषणं कृत्वा एकत्र स्थापयामः। अधुना 15 निमेषाः व्यतीताः। इदानीमत्र लवणं संयोज्य मिश्रणं कृत्वा पुनः शरावं पिधाय 10 निमेषान् यावत् पचामः। अधुना 10 निमेषाः व्यतीताः। तेट्लाग्रन्थयः, उर्वारुकखण्डाः, पनसबीजानि च समीचीनतया पक्वानि जातानि। इदानीमत्र गुडं पेषितं पदार्थं जलं च योजयित्वा समीचीनतया मिश्रणं कृत्वा चमसद्वयं यावत् नारिकेलतैलं च उपरि स्थापयित्वा क्वथनं कारयामः। अधुना क्वथनं जातम्। अग्निं निर्वापयामः। अन्ते सर्षपान रक्तमरीचिकाः कृष्णनिम्बपर्णानि च योजयित्वा व्याघरणं कृत्वा अत्र योजयामः। इदानीं तेट्ला क्वथितं सज्जमस्ति। ओदनेन सह भोक्तुम् इदं क्वथितं स्वादिष्टं भवति। क्वथितमिदं भवन्तः अपि निर्माय भवताम् अनुभवं सन्देशविभागे स्थापयन्तु। धन्यवादाः। पुनर्मिलामः।